नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। हरिः ओम। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्या स्वरूपान्तां शारदां प्रणमाम्यहम्। ओम नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो वंशशिभ्यो नमो महद्भ्यो गुरुभ्यः। सर्वोपप्लवरहित प्रज्ञान घन प्रत्यगर्थो ब्रह्मैवाहमस्मि। श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। विशेषिताः काम इच्छादयः सर्वे आत्मगुणाः। ते सर्वे गुणाः आत्माश्रयाः आत्मानमाश्रित्य तिष्ठन्ति इति वदन्ति। इदं प्रसिद्धमेव खलु। कामसङ्कल्पादयः सर्वे धर्माः आत्मधर्मः अन्तःकरणधर्मः। एवमुच्यते चेत् आत्मा चेत् कामना इति यः धर्मः स चेत् धर्मः आत्मनि स्यात्। आत्मा कथं शुद्धो भवति इति प्रश्नः। आत्मनः स्वयं ज्योतिष्वं शुद्धत्वं इदानीं प्रतिपाद्यते। नैयायिकरीत्या यथा उच्यते कामनादयः सर्वे अवश्यम् आत्मधर्माः स्वीकर्तव्याः। तन्मध्ये खलु ज्ञानम् आत्मधर्मः खलु। अतः इच्छा आत्मधर्मः एवं। अतः ज्ञानेच्छादयः एवं कामना च आत्मधर्मः इति स्वीकर्तव्यम्। आत्मधर्मत्वे आत्मशुद्धत्वं कथम् इति एकः प्रश्नः। एवमेव भर्तृप्रपञ्चादीनां पक्षोऽपि वर्तते। भर्तृप्रपञ्चादीनां पक्षः विलक्षणः। कुतः आत्मा यदि उपयन् अपयन् धर्मः विकरोति हि धर्मिणम् इति नियमः। उपयन् अपयन् धर्मः किञ्चित् क्षणद्वयं ज्ञानं तिष्ठति, क्षणद्वयं तिष्ठति, क्षणद्वयं अग्रिमक्षणे ज्ञानं नश्यति स्वीक्रियते चेत् तर्हि एकस्मिन् गृहे एकः पुरुषः शुद्धः जपं करोति। एकस्मिन् प्रकोष्ठे कोणे उपविश्य जपं करोति। तस्मिन् कोणे उपविश्य वारं आगच्छति गच्छति, आगच्छति वारं विधाय गच्छति आगच्छति, गच्छति आगच्छति इत्युक्तौ अन्तर्विद्यमानस्य कियान् क्लेशो भवति तदेकम्। गमनागमनयोः प्रकोष्ठमपि मलिनं भवति खलु। उपयन् अपयन् धर्मः विकरोति हि धर्मिणम्। वारं वारम् अन्तः प्रकोष्ठे कोऽपि मास्तु, परन्तु यस्मिन् प्रकोष्ठे वयं गच्छामः तत् प्रकोष्ठं मलिनं भवति वा न वा? इति उपयन् अपयन् धर्मः विकरोति हि धर्मिणमिति लोके एव सिद्धम्। इति कृत्वा नैयायिकरीत्या अत्र ज्ञानं गच्छति आगच्छति आगच्छति गच्छति आगच्छति गच्छति इति कल्प्यते चेत् किं भवति? आत्मनः विकारित्वम् आयाति। आत्मनि विकारः अङ्गीकर्तव्यः आपतति।
तत्तु तवापि नेष्यते इति कृत्वा नैयायिकसिद्धान्तरीत्या एते धर्माः आत्मधर्माः इति न कल्पनीयम्। इदन्तु वारं वारं प्रत्याख्यातमेव, तत् प्रतिपादने अत्र तात्पर्यं नास्ति। भर्तृप्रपञ्चपक्षः वक्तव्यः, तदर्थम् अयम् एकेन वाक्येन अयम् अंशः उक्तः। भर्तृहरीते भर्तृप्रपञ्चस्य पक्षस्तु विलक्षणः। कामः, इच्छादयः, कामनाः, विषयवासनाः हृदयमाश्रित्य तिष्ठन्ति। भर्तृप्रपञ्चस्य विलक्षणः पक्षः कः इत्युक्तौ, इदानीं तैलभाण्डं वर्तते। तैलभाण्डं ज्ञायते खलु, बहिः समोसा इत्यादि निर्माणं कुर्वन्ति, चाट् निर्माणं कुर्वन्ति खलु। तदर्थम् एकं भाण्डं स्थापयन्ति अयोमयम्। तत्र तैलेन ये पदार्थाः स्थाप्यन्ते तत् तैल पात्रप्रक्षालनानन्तरमपि सः गन्धः अनुवर्तते खलु। कुतः अनुवर्तते? बहु इतोपि स्पष्टं वक्तव्यं चेत् इदानीं लशुनादिभक्षणेन लशुनगन्धस्तु सुलभं न गच्छति खलु। तेन कारणेन न गच्छति, इतरत् सर्वं गतं चेत् तत् किमर्थं न गच्छति इत्युक्तौ तद् अस्य गन्धः पुटपाकतैलम् इति वदति। तत्र अस्य सः तादृशः रसः वर्तते, तद् रसवशात् तत् संश्लिष्टं भवति खलु। क्षालितेऽपि वस्तूनि तत्र गन्धो न गच्छति, संपूर्ण बहु प्रायः 90% गन्धः गच्छति चेदपि 10% गन्धः तथैव अवशिष्यते खलु। क्षालितेऽपि पात्रे तदेव पुटपाकतैलम् इत्युच्यते। तद् पुटपाकतैलम्। ते किं वदन्ति भर्तृप्रपञ्चादयः, एते सर्वे धर्माः अन्तःहृदि, अन्तःकरणेन, अन्तःकरणम् इत्युच्यतां हृदयम् इत्योच्यताम्, हृदये वर्तन्ते चेदपि पुटपाकतैलन्यायेन आत्मनि सङ्क्रामन्ति। वस्तुतः अयं लशुनगन्धः लशुने एव वर्तते, पात्रे नास्ति, परन्तु पात्रे पाकवशात् संलग्नता जाता इति कृत्वा इदमपि पात्रं तद्गन्धवत् भवति। वस्तुतः अस्मिन् सः गन्धः नास्ति खलु। लशुने विद्यमानः गन्धः एव तत्र सङ्क्रान्तः, तत्र भाति। तद्वत् यद्यपि एते धर्माः हृदिश्रिताः, परन्तु तैलवत् आत्मनि सङ्क्रामन्ति, तस्य अभिप्रायः। तत्र तस्य खण्डनं कुर्वन्ति भगवत्पादाः। पुटपाकतैलस्थले तत्र गन्धरेणवः सन्ति खलु, गन्धरेणवः। तत्र गन्धाश्रयाः ये पुष्परेणवः ते तथैव सूक्ष्माः अवस्थिताः इति कृत्वा तत्र गन्धो भवति। किं तत्र सूक्ष्मः रेणवः, सूक्ष्माः ये गन्धाश्रयाः पुष्परेणवः, गन्धरेणवः, यद्वशात् लशुनरेणवः, पुष्पं स्वीक्रियते पुष्पं, लशुनं स्वीक्रियते चेत् लशुनं, तस्य सूक्ष्माः अंशाः इतोपि अवशिष्टाः इति कृत्वा पात्रे सः गन्धो नास्ति, पात्रे यत् लशुनलेखो वर्तते अतिसूक्ष्मः तस्यैव गन्धः इति तद्वत् अत्रापि अन्तः आत्मन्यपि केचन धर्माः एवं सन्ति इति अङ्गीकर्तव्यम्। तद्दृष्टान्तः उच्यते चेत् मोक्षदशायामपि पुटपाकतैलवत् अत्रापि गन्धाश्रयाः पुष्परेणवः यथा दृष्टान्ते सन्ति, तद्वत् आत्मन्यपि तथा केचन रेणवः, रेणसदृशाः केचन सन्ति इति अवश्यम् अप्यपेयम्। तत्तु मम तदा सति शुद्धत्वभङ्ग एव। अतः
दृष्टान्तः समीचीनो वर्तते इत्यभिप्रायेण विषयो न ग्राह्यः। यदा त्वदुक्तरीत्या हृदिश्रिताः कामनादयः आत्मनि सङ्क्रामन्ति इति यदा उच्यते सूक्ष्मरूपेण अन्तःकरणे ताः कामनाः तिष्ठन्ति इति अभिज्ञीकर्तव्यम्। सूक्ष्मरूपेण पुष्परेणवः गन्धाश्रयाः ये पुष्परेणवः तत्र पात्रादिषु सन्ति तत्रापि अन्तःकरणे सूक्ष्माः सन्ति इति अङ्गीकर्तव्यम्। तथा सति असङ्गत्वं श्रुत्या उच्यते। केनापि अयं केनापि अयं संगो न केनापि अयं सक्तो न असङ्गत्वं श्रुत्या प्रतिपादितम्। इदानीम् असङ्गत्वं भग्नं स्यात् इति कृत्वा अनेन दृष्टान्तेन आत्मने सङ्क्रमः यः उक्तः सः न समीचीनः। यद्यपि भर्तृप्रपञ्चं दृष्टान्तेन सम्यगेव अस्ति खलु इति भाति। केनापि हृदिश्रितत्वमेव धर्माणां स्वीक्रियते तस्य सङ्ग्रामः उच्यते। वेदान्तेपि एवमेव खलु उच्यते। न एवं नोच्यते इति वदति। अस्माकं तादात्म्याध्यासः अन्तःकरण आत्मनोः भेदो न ज्ञायते इति कृत्वा अयोदहत्यदेव दृष्टान्तः। अयस्तादात्म्यापन्न बन्धौ दह्यमानायां वयोदहति इति व्यवहारः। तथा एव अत्र तादात्म्यमेव अध्यवसनीयं न तु त्वदुक्तदृष्टान्तः इति अत्र समाधानम्। अथ सर्वे प्रमुच्यन्ते कामायेऽस्ति हृदि श्रिताः। कामायेऽस्ति हृदि श्रिताः। इदानीं सः पृच्छति श्रुतिः साक्षात् वदति खलु सर्वे प्रमुच्यन्ते कामायेऽस्ति हृदि श्रिताः इति श्रुतिः कामनादयः सर्वे धर्माः हृदयमाश्रित्य इति तत्र हृदि इति विशेषणेन केचन धर्माः हृदये केचन धर्माः न केचन काश्चन कामनाः हृदि काश्चन कामनाः आत्मनि इति भावयितुं शक्यते खलु इति पुनः भर्तृप्रपञ्चः वदति। सः किं वदति? श्रुति भवन्तः किं वदन्ति? हृदि कामायेस्य हृदि श्रिताः इति हृदि इति विशेषणं दत्तम्। यदि सर्वे धर्माः हृदये एव वर्तन्ते आत्मनि न सन्ति तर्हि हृदि इति किमर्थं वक्तव्यम्? न वक्तव्यम्। हृदि मम कः तत्र श्रुतेः अभिप्रायः कः? हृदि विद्यमानाः कामनाः नश्यन्ति आत्मनि विद्यमानाः कामनाः न नश्यन्ति इत्युक्ते हृदि श्रिताः इति वक्तुं शक्यते। अन्यथा कामनाः नश्यन्ति इत्येव वक्तव्यम्। कामायस्य कामाः अस्य ये कामाः सन्ति ते सर्वे नश्यन्ति इति वक्तव्ये हृदि श्रिताः कामनाः नश्यन्ति इति कथनेन अन्यत्रापि बेङ्गळूरुमध्ये स्थितः अनिरुद्धः इति कथनेन अन्यत्रापि अनिरुद्धः अस्ति इति ज्ञायते खलु। तद्वत् हृदि श्रिताः कामनाः इति कथनेन अन्यत्रापि कामनाः सन्ति इति प्रतीयते। श्रुत्या यतः कामायस्य हृदि श्रिताः इत्युच्यते ततः कामनाः द्विविधाः हृदये स्थिताः आत्मनि च स्थिताः इति विभागः किमिति न क्रियते इति सः भर्तृप्रपञ्चः पृच्छति। तदा तत्समीचीनं नास्ति। भोः कामनाः काश्चन कामनाः अतीताः विषयदोष संदर्शन काश्चन कामनाश्च विषयदोष दर्शनात् निवृत्ताः काश्चन कामनाः प्रगाढाः काश्चन कामनाः बल्वजाः। अतः एव ते पश्यन्तु काश्चन कामनाः अतीताः काश्चन कामनाः कामना तु भवति अनन्तरं पश्यति भो इयं या कामना क्रियते सा कामना समीचीना नास्ति इति। यदा समीचीनां स्त्रियं पश्यति मनस्तु तथा आकृष्यते तथापि
शास्त्रसंस्कारः बुद्धिसंस्कारः अस्ति अयं विषय अयं यः अन्यथा स्त्रीपर्यन्तं मास्तु श्रौर्यं पुरतः धनं दृश्यते गुरोर्धनं दृश्यते गुरुधनं दृष्ट्वा लोभो जातः झटिति तस्य विस्मृतं तस्य स्मरणं जातं गुरु धनापहरणं न कर्तव्यं गुरुवर्जनं न सम्पादनीयं गुरोः धनं न तस्करणीयम् इत्यभिप्रायेण पूर्वं कामना जातापि विषयदोष सन्दर्शनेन निवृत्तो भवति अतः ताः अपि कामनाः विलक्षणाः एवं विषयदोषणा निवृत्ताः काश्चन कामनाः प्रगाढाः भवन्ति अवश्यं कर्तव्यं मया अद्य गन्तव्यमेव इति भवति परन्तु काश्चन गाढः सो अस्माकं यथा अनिरुद्धस्य कृष्णेन्दुस्य विद्यायाम् इच्छा भवति पठामश्चेत् पठामः न पठामश्चेत् खलु काश्चन कामनास्तु बल्बजाः भवन्ति पठनीयमिति इच्छा भवति परन्तु प्रगाढो न भवति चेत् असति बाधके पठनं खलु अन्यत् किमपि कार्यं नास्ति चेत् पठामः किमपि कार्यम् अस्ति चेत् न पठामः काश्चन कामनाः तादृशाः अपि भवन्ति अप्रगाढाः अतएव यतः प्रगाढा कामनाः प्रगाढाः न भवन्ति अतएव ताः प्रवृत्तौ कारणानि न भवन्ति तत्र तद्विषये प्रवृत्तिर्न भवति परन्तु वर्तमानकाले कश्चित् बुद्धिमान् एवं वदति कामायस्य हृदि श्रिताः इत्यस्य अभिप्रायः श्रुत्यर्थः इदानीं सम्यक् निरूप्यते हृदि श्रिताः इति किमर्थम् उक्तं श्रुत्या इत्युक्तौ सर्वे कामाः इत्युच्यन्ते चेत् सर्वे इत्यते अतीताः अनागताः अपि आगमिष्यन्ति अतीताः अनाश्वः अहं किं कामये तेन कः दोषः भवति इति विचारणापेक्षया वर्तमानकाले यादृशीं कामनां करोमि तादृश्या कामनया मम यादृशः क्लेशः जायते यादृशं च दुःखं भवति इति यः अनुसन्धत्ते स खलु बुद्धिमान् अग्रे किं जातं मया ह्यः दोषः कृतः किं कुर्मः ह्यः यत् जातं तत् जातं वर्तमानकाले अस्मिन् शरीरे ये कामनायाः कामनाः सन्ति तासां कामनानां निवृत्तये खलु पुरुषेण प्रयासः कर्तव्यः अतीत अनागत विषये चर्चां यः करोति सः कामना विषये सः बुद्धिमान् इति न दृश्यते अतः हृदि श्रिताः इत्यभिप्रायेण इति वाक्येन श्रुतिः इदं विवक्षति किमिति अवर्तमानकालीनाः सर्वाः कामनाः निवर्तनीयाः इत्यभिप्रायेण प्रतिशब्दप्रयोगं करोति न तु हृद्यपेक्षया अन्यत्रापि कामनाः सन्ति इत्यभिप्रायेण अतः भर्तृप्रपञ्चस्य व्याख्यानम् एतद्विषये दुष्टम् प्रयत्नातिशयेन वर्तमानाः कामनाः चेतव्याः इत्यर्थः सुषुप्तिदशायां कामनानां निषेधात् जाग्रत् स्वप्नावस्थयोः कामः आत्माश्रयः इति अंगीकर्तव्यम् इति कश्चित् ब्रूयात् तं प्रति ब्रूयात् तदा बुद्धिरूप उपाधिवशात् कामाश्रयत्वम् आत्मनि भाति असङ्गो पश्यन्तु भवन्तः किमर्थं हठं कुर्वन्ति कामायस्य हृदि श्रिताः इति वर्तते लोके अनुभवति अहम् इच्छावान् अहम् ज्ञानवान् इति आत्माश्रितया गुणाः भान्ति मम इच्छा वर्तते मम कामना वर्तते इति आत्माश्रयतया इच्छादयः भान्ति एवं भान्ति चेत् श्रुत्यापि कथं हृद्याश्रयत्वेन उक्तम् इति एकम्
प्रतीतेः का कथा इत्युक्तौ तदा पश्यन्तु सुषुप्त्यवस्था इति एका अवस्था वर्तते तस्यामवस्थायाम् आत्मनः कामाश्रयत्वम् अनुभूयते वा न न अनुभूयते न अनुभूयते इति कृत्वा भवता कामाश्रयत्वं कदा कल्पनीयं जाग्रदवस्थायां स्वप्नावस्थायामेव कल्पनीयम् सुषुप्त्यवस्थायां तु न कल्पनीयं तर्हि ज्ञातम् सुषुप्त्यवस्थायाम् एताः कामनाः कुत्र सन्ति इत्युक्तौ तदर्थम् अन्वेषणीयम् खलु आम् तदर्थं वदन्ति सुषुप्त्यवस्थायां कामनानां विषयकात् तत्र विषये एव नास्ति खलु अतः तत्र कामना विषयो नास्ति कामनापि नास्ति कामनानां विषयकात् जाग्रदवस्थायां स्वप्नावस्थायां कामः आत्माश्रयः इति वक्तव्यम् इति बुद्धि कुतः श्रुतेः अभिप्रायः एवं वर्णयामि महोदय स्वप्नावस्थायां सर्वदा तु कामना न भवति यथा कश्चित् विषयः दृष्टः स्वप्नावस्थायां तदा तस्य विषये तु कस्यचित् कामना भवति न भवति कश्चित् जाग्रदवस्थायामपि सर्वदा कामना न भवति खलु तथा बाहुल्यं सम्यक् आगच्छताम् हृदि श्रिताः श्रुत्या कामा यस्य हृदि श्रिताः परिणयं कदा भवति जाग्रदवस्थायां स्वप्नावस्थायामेव भवति सुषुप्त्यवस्थायां तु अन्तःकरणमपि लीनम् सुषुप्त्यवस्थायां कामना कर्तुं न शक्यते सुषुप्त्यवस्था भवता वक्तव्यं चेदपि भर्तृप्रपञ्चेन हृदिश्रितत्वम् उक्त्वा इदानीं भर्तृप्रपञ्चस्य कः पक्षः चलति आत्महृदये एव कामनाः सन्ति ताः कामनाः आत्मनि सङ्क्रामः अयं सङ्क्रमः भवता सुषुप्त्यवस्थायां कर्तुं वक्तुं न शक्यते सुषुप्त्यवस्थायाम् अन्तःकरणमेव नास्ति अवश्यं भवता वक्तव्यं चेत् जाग्रदवस्थायां स्वप्नावस्थायामेव वक्तव्यमस्ति तत्रैव उच्यते सुषुप्त्यवस्थायां नोच्यते इति भर्तृप्रपञ्चवादी प्रति उच्यते इदं विलक्षणं जातं तर्हि नाम तर्हि यथाश्रुतार्थः त्वयापि न ग्राह्यः इत्येव जातम् मया एव त्वयापि यथाश्रुतार्थः ग्राह्यः अत्र कश्चन परिष्कारः कर्तव्यः इत्येव स्थिते श्रुत्यन्तरसहकारेण श्रुत्यन्तरे अन्यासु उपनिषत्सु यथा प्रतिपादितम् तथैव अत्र प्रतिपादय इत्यभिप्रायेण अत्र भाष्यकाराः समाधानं वदन्ति जाग्रत् स्वप्नावस्थायां कामः आत्माश्रयः इति वक्तव्यं तदा तदपि न समीचीनं कुतः जाग्रदवस्थायां किं जातं स्वप्नावस्थायां च किं जातं बुद्धिरूपः उपाधिः उपलभ्यते कृत्वा बुद्धेः अयं तादात्म्यापन्नो जातः अन्तःकरणेन आत्मनः तादात्म्याध्यासो जातः इति कृत्वा तत्र ते धर्माः भान्ति यदा बुद्धिरूपः उपाधिर्नास्ति तदा बुद्धिगताः धर्माः आत्मनि नैव भान्ति इति सुषुप्तो अनुभूतमस्ति इति कृत्वापि तदीयदृष्टान्तः न समीचीनः यदि आत्मश्रुतिश्रिताः पुटपाकतैलदृष्टान्तेन तत्र सङ्क्रामः इत्युच्यते चेत् सुषुप्तो किमर्थं भानं नास्ति इति वक्तव्यम् दासः ब्रूयात् सुषुप्तो अन्तःकरणं नास्ति खलु अन्तःकरणमिति भवता नोच्यते हृदयमित्युच्यते तदा तु हृदयं तु वस्तु अस्ति एव अन्तःकरणं हीनं भवति चेदपि अन्तःकरणं हृदयस्यापि अधिष्ठानम् आधारं भवति तत्तु अस्त्येव हृदयपुण्डरीकम् इत्युच्यते अतः तदुक्तव्याख्यानं समीचीनम् इति वदति इदानीं त्वया किं पृच्छ्यते आचार्य मया पृच्छ्यते
स्वप्नावस्थायां तु सदैव अस्माभिः किमपि काम्यते इति नास्ति। कश्चित् विषयः दृष्टः स्वप्नावस्थायां, तदा सः विषयः अस्माकं प्रीतिः अस्ति वा न? स्वप्नावस्थायां कामना नास्ति। स्वप्नावस्थायां जाग्रत् वासनाः कार्यं कुर्वन्ति। आम्, यथा वृक्षादिकं दृष्टं, वृक्षादिकं तत्र समुद्रादिकं दृष्टं, किन्तु तत्र तु अस्माकं तथा प्रीतिः नास्ति वा, अथवा तस्मिन् विषये अस्माकं कामना नास्ति सर्वदा। कामना किमर्थं त्यजः? कामना नास्ति चेत् किमर्थं गृहं दृश्यते? कामना नास्ति चेत् किमर्थम् अस्माकम् अपेक्षितं वस्तु तत्र दृश्यते? यतः दृश्यते अतएव खलु देवतादर्शनं। स्वप्ने देवतादर्शनं भवति, योग्यमेव आवश्यकं। देवतादर्शनं किमर्थं? वयं तथा जपं कृत्वा अनुष्ठानं कृत्वा खलु देवतादर्शनं प्राप्नोति इति। अतः अत्र विवक्षितः अंशः अयं हृदिश्रिताः इत्यनेन सुषुप्त्यवस्थायां कामनानां निषेधः, जागृतावस्थायां स्वप्नावस्थायां कामनादयः आत्माश्रिताः इति अङ्गीक्रियताम्। इदमपि मया इदं वक्तुं मध्ये स्मारितः। कामायस्य अथ सर्वे प्रमुच्यन्ते कामायस्य हृदिश्रिताः इति वर्तते। इदं वाक्यं कस्मिन् प्रकरणे वर्तते? सुषुप्तिप्रकरणं वर्तते। अथ यदा सुषुप्तो भवति सर्वे कामाः प्रमुच्यन्ते, कामा यस्य हृदिश्रिताः इति सुषुप्तिप्रकरणे वर्तते। यतः इदं वाक्यं सुषुप्तिप्रकरणे वर्तते, अतः सुषुप्तिदशायाम् एव एते आत्मधर्माः न भवन्ति। स्वप्नावस्थायाम् एवं जाग्रदवस्थायां च एते धर्माः आत्मधर्माः एव भवन्तु। सुषुप्त्यवस्थायां तु एते हृदयधर्माः भवन्तु इति प्रष्टुः अभिप्रायः। तेन तथैव व्याख्यातं भर्तृप्रपञ्चेन। तदा भाष्यकारः पृष्टं खलु, तदपेक्षया सर्वत्र हृदिश्रितत्वमेव स्वीकृत्य यत्र आत्मनि अभ्यासो वर्तते तदा आत्माश्रितया भानम्। सुषुप्तौ तु आत्माभ्यासो नास्ति कृत्वा आत्माश्रयतया न भानम् इति व्याख्यानं सुलभं वा? अन्यत् तदुक्तरीत्या इदं वाक्यं सुषुप्तिप्रकरणे वर्तते इति कृत्वा सुषुप्तिकाले एते सर्वे धर्माः हृदिश्रिताः, इतरन्तु तु आत्माश्रिताः इति व्याख्यानं युक्तं वा इति सुधियो विभावयति। सुधियो विभावयन्तु नाम प्रथमतयो विधान कुर्वन्तु इत्यस्य को अभिप्रायः। किंचित इसका इस्तेमाल करो। भाष्यकार जी कह रहे हैं कभी कभार इसको भी इस्तेमाल कीजिए। कृतबुद्धयो विधान कुर्वन्ति। किंच एते कामनादयः धर्माः यदा आत्मधर्मासु तदा आत्मनः स्वयं ज्योतिष्ठं खलु अस्मिन् प्रकरणे प्रक्रान्तं। स्वयं ज्योतिष्ठस्यापि भङ्गः स्यात्। कथम्? आत्मधर्म नैयायिकरीत्या एते धर्माः अन्तःकरणधर्माः न भवन्ति, आत्मधर्माः एव भवन्ति इति नैयायिकवासनया उच्येत। तर्हि श्रुत्या आत्मनः स्वयं ज्योतिष्ठं यत् प्रतिपादितं तद् भग्नं स्यात्। तत् कथं भग्नं स्यात् इत्युक्तौ कथमिति चेत् अन्तःकरणे विद्यमानाः कामनादयः आत्मप्रकाशादेव भाषन्ते इति स्वीकर्तव्यम्। अदीयं वाक्यं श्रूयते वा? आम्, श्रूयते। अंतःकरणे विद्यमानाः कामनादयः आत्मप्रकाशादेव भासन्ते। अतः
आत्मा स्वयं ज्योतिः अयमपि इदानीम् आत्म यदि यदा एते सर्वे धर्माः अन्तःकरणे वर्तन्ते अन्तःकरणे विद्यमानानां तेषां धर्माणां प्रकाशः आत्मप्रकाशेनैव कर्तव्यः। तदर्थम् आत्मा स्वयं ज्योतिः इति निरूपितः। यदि एते धर्माः कामनादयः आत्मधर्माः भवेयुः तर्हि नेत्र चक्षुः चक्षुषं न पश्यति खलु, न पश्यति। पश्यन्तु, यदि एते धर्माः प्रतिष्ठिताः आत्मज्योतिषा एतेषां प्रकाशो भवेत्। एते सर्वे धर्माः आत्मनि वर्तेरन् एते धर्माः आत्मनि वर्तेरन् तर्हि अस्य आत्मा प्रकाशकः इति स्वीकर्तव्यम्। स्वस्य स्वयं प्रकाशकः स्वचक्षुषः यथा चक्षुः चक्षुषं न पश्यति, श्रोत्रेन्द्रियं श्रोत्रं न शृणोति, यथा तद्वत् अत्र स्वयं प्रकाशोऽपि आत्मा तद्धर्मान् ग्राहयितुम् असमर्थः स्यात्। लोकदृष्टान्तेन खलु, मम शिरसि यद् वर्तते तदहं द्रष्टुं न प्रभवामि, अन्येनैव द्रष्टव्यम्। तद्वत् आत्मना आत्मधर्माः कामनादयः ग्रहीतुं शक्यन्ते इति वक्तुं न शक्यते इति कृत्वा अवश्यं यतः आत्मनः स्वप्रकाशकत्वं आत्मप्रकाशादेव बुद्ध्यादीनां भागम् इति यतो निरूप्यते, अतः एव एते सर्वे धर्माः आत्मधर्माः न भवन्ति, अपि तु हृदयधर्माः अन्तःकरणधर्माः इति स्वयं ज्योतिष्ठप्रतिपादनेनापि अवगम्यते। समीचीनं वा? अयमपि मुख्यः अंशः। केचन अतः तदुक्तयतः भर्तृप्रपञ्चपक्षः न समीचीनः। इतोपि केचन एवं वदन्ति, परमात्मनः एकदेशः जीवः इति, तस्मिन् जीवे कामनादयः आश्रिताः भवन्ति इति। इदं सर्वशास्त्रविरुद्धं वर्तते। कुतः? भवद्भिः जीवाश्रितत्वं मात्रं नोक्तं, परमात्मनः एकदेशो जीवः, तस्मिन् जीवे कामनादयः सन्ति चेत् परमात्मनः निरवयवस्य सावयवत्वं कल्पितं स्यात्। तद् दुष्टं। परमात्मा तु निरवयवः, अपि च प्रत्यग्रूपः, सः एकः। जीवपरमात्मनोः भेदो नास्ति, तस्य अवयवः तस्य भेदः इति वक्तुं न शक्यते इति कृत्वा अयम् उपनिषत्सम्मतसिद्धान्तो नास्ति। यदा जीवः परमात्मनः एकदेशः इत्यङ्गीक्रियेत तर्हि आत्मनः सावयवत्वं प्रसज्येत। अतः यद् अस्माकम् अद्वैतवेदान्ते जीवब्रह्मैक्यं विषयः तत्सिद्ध्यर्थम् अवश्यं कामनादयः हृदिश्रिताः इति यथाश्रुतार्थ एव ग्राह्यः। तत्र प्रतीतिनिर्वहणं तु अयोदहति इति नियम दृष्टान्तेन अयस्तादात्म्यापन्ने बन्धौ वह्यमाने यथा अयोदहति इति व्यवहारः अन्तःकरणतादात्म्यापन्ने आत्मनि आत्मा पश्यति, अहं पश्यामि, अहं अंतःकरण अहंकारदादात्म्यापन्नम् इत्यर्थः इति तत्र स्थितिं कल्पयन्ति। यद्वैतन्न इदम् अयं समीचीनः अंशः जातः। यद्वैतन्न पश्यति पश्यन् वै तन्न शृणोति। अग्नेः उष्णत्वं यथा स्वभावः तथा चैतन्यम् आत्मस्वभावो भवति चेत् सुषुप्तिकाले किमर्थं नानुभूयते? अयं समीचीनः। वह्निः अस्ति,
अद्य रात्रौ प्रातःकाले वह्निः दहति सायंकाले वह्निर्नः दहति इति अभवति वा? न भवति। कुतः? यतोहि दग्धृत्वं वह्नेः धर्मः अस्ति। स्वभावः धर्मः इति मन्यते। दग्धृत्वमिति स्वभावः धर्मो मास्तु। अविनाशिसम्बन्धेन तदस्ति। चैतन्यं स्वभावश्चेत् तर्हि जाग्रदवस्थायां चैतन्यम् अनुभूयते, स्वप्नावस्थायां चैतन्यम् अनुभूयते, सुषुप्त्यवस्थायां किमर्थं चैतन्यं नानुभूयते? सायंकाले वह्निः न दहति इति नास्ति खलु? नास्ति। भवन्तः वदन्ति आत्मनः स्वभावः चैतन्यम्। आत्मनः स्वभावश्चेत् चैतन्यं, सुषुप्तिकाले किमर्थं चैतन्यं नास्ति इति अयं प्रश्नः समीचीनः। चैतन्यं नाम ज्ञान, चेतन, व्यवहारः। यदा तस्मिन् समये नाम सुषुप्ति समये चैतन्य स्वभावं न जहति, इदम् अवश्यं वर्तते। नास्ति तस्यामपि अवस्थायां सः सुषुप्त्यवस्थायामपि आत्मा चैतन्य स्वभावं न परित्यजति इति यदि यद्युच्येत तर्हि मया उच्यते तर्हि जागृतदशायामिव विषयज्ञानवानेव स्यात् सः। यदा मया लोके एवं पदार्थो न दृष्टः, अयं चेतनः परन्तु किमपि न जानाति इति न दृष्टः। चेतनश्चेत् जानात्येव, अयं जडपदार्थः अतो न जानाति इति समीचीनम्। अयं चेतनः एव परन्तु किमपि न जानाति इति भवति वा? न भवति। भवन्तः वदन्ति सुषुप्त्यवस्थायाम् आत्मा चेतनः तथापि न जानाति, इदं किं जातं, विलक्षणमस्ति इति चेत् तदा न बाह्यम् अन्तरं किञ्चन वेद नान्तरम् इति सुषुप्ति समये बाह्य घटादि वस्तूनि आंतर सुख दुःख भयादीनि वस्तूनि च न गृह्णाति इति श्रुतिर्वदति। इदं विरुद्धं खलु इति चेत् यद्वै तन्न पश्यति पश्यन् वै तन्न पश्यति इति समाधानम्। यद्वै तन्न पश्यति पश्यन् वै तन्न पश्यति इत्यनेन आत्मा चैतन्य स्वभावः इति कृत्वैव पश्यन् वै न पश्यति विषय विशेष विज्ञानवान् विषय विशेष विज्ञान रहितोऽस्ति। पश्यतु श्रुत्या पश्यन् वै न पश्यति, सुषुप्त्यवस्थाम् अधिकृत्य पश्यन् वै न पश्यति, पश्यन् वै न पश्यति, पश्यति चेत् पश्यति, न पश्यति चेत् न पश्यति। भवदीय पठनिव पठति न पठति इति जातं। पठति वा न ज्ञायते, न पठति वा प्रतिनित्यं पाठार्थम् आगच्छति। कः जानाति? भवदीयवदेव जातं। पठन् वै न पठति इति जातं। प्रतिनित्यं पाठस्तु चलति, पठनं नास्ति। पश्यन् वै न पश्यति इति वदन्ति। पश्यति चेत् पश्यति इति वद, न पश्यति चेत् न पश्यति इति वद। पश्यन् वै न पश्यति इत्युक्तौ बोधः कथं श्रुतिर्वदति? पश्यन् वै यद्वै तन्न पश्यति, पश्यन् वै तन्न पश्यति, पश्यन् न पश्यति। अस्य अर्थः ज्ञातव्यः। तदा भाष्यकाराः वदन्ति पश्यन्तु, पश्यन् इत्यनेन तस्य आत्मा चैतन्य स्वभावः इति कृत्वैव पश्यन् वै तन्न पश्यन् वै न पश्यति इति कथनेन विषय विशेष विज्ञानं नास्ति इति कृत्वा। कुतः विषय विशेष विज्ञानं नास्ति? इन्द्रियादीनि मनश्च तत्र कार्यं न करोति। विषयग्रहणं तु इन्द्रियद्वारैव कर्तव्यं। विषयसम्बन्धः आत्मनः विषयद्वारा मनोद्वारैव कर्तव्यं। शुद्धचैतन्यं वर्तते,
प्रकोष्ठे लैट् ज्वलति परन्तु यावत्पर्यन्तं तस्मिन् घटो नानीयते तेन घटेन चक्षुस्सन्निकर्षरूपेण न सम्पाद्यते तर्हि चक्षुस्सन्निकर्षश्च नानीयते तावत्पर्यन्तं भवता घटस्य सत्ता न ज्ञायते खलु। एतावत्मात्रेण यदा मया घटो न ज्ञातः तद् प्रकोष्ठगत प्रकाशस्य कोऽपि उपयोगो नास्ति इति कृत्वा प्रकाश एव नास्ति इत्युच्यते वा? न उच्यते। प्रकाशः पूर्वं वर्तते अनन्तरं घटः आनीतः घटेन चक्षुस्तन्निकर्षः जातः इत्यथा तद्वत् तत्र सुषुप्त्यवस्थायां चेतनः पश्यन् चेतनस्वरूपः आत्मा वर्तते तस्य इन्द्रियाभावात् इन्द्रियस्य च विषयसम्बन्धापि वृत्तिर्भवति वृत्तिः तदा सम्बन्धार्था वृत्तिर्नास्ति इत्येवं स्थिते भवन्तः वृथा अन्यदेव अपरकन्ति इति वदति। अवगतं वा? रमणीयं समाधानम् उक्तम्। तेन किं तद् न श्रुतं म्यूट् जातमासीत्। यद्वैतं न पश्यति अग्निः कदाचित् दहति न दहति इति इति यथा तथा चेतनोऽपि कदाचित् चैतन्यं कदाचित् अचैतन्यम् इति कथम् इति पृष्टे भोः चेतनः सर्वदा सः चेतनः एव परन्तु चैतन्य अयं चेतनः इति कृत्वा सर्वदा विषयं गृह्णाति इति उच्यते वा? न उच्यते। कुतः अयं चेतनः व्यापकः सर्वदा सर्वेण विषयेण सम्बद्ध एव वर्तते इति कृत्वा सर्वमपि वस्तु सर्वदा सर्वस्य प्रतीयात् तत्तु अनिष्टं तद्व्यामोहनार्थं किं क्रियते? वृत्तिः आवरणम् इति अविद्या इति आवरणमिति आवरणभङ्गः इति अनेके पदार्थाः कल्प्यन्ते। इदानीम् आवरणस्य भङ्गः केन भवति? इन्द्रियद्वारा भवति इति वक्तव्यं, प्रमाणद्वारा भवति इति वक्तव्यम् इति यावत्पर्यन्तं विषयो नास्ति सुषुप्त्यवस्थायाम् इन्द्रियं नास्ति इन्द्रियं नास्ति इति कृत्वा विषयसम्बन्धो नास्ति इति कृत्वा आत्मप्रकाशः तत्र न जातः। भावन्मात्रेण अस्य स्वभावो गतः न इति वदति। यथा शमीगर्भात् अग्निं मन्थति इति शमीगर्भे सर्वस्मिन्नपि काष्ठे अग्निः लीनो वर्तते एवं निष्पीड्यमाने अग्निरायाति इति प्रसिद्धिरस्ति। अन्तः सः अस्ति चेदेव खलु सः निष्पीड्यमाने बहिरायाति। यावत्पर्यन्तं निष्पीडनं न कृतं तावत्पर्यन्तम् अन्तरः अपि नास्ति इत्युच्यते वा? दर्शने बहिरायाति। तस्य अभिव्यक्त्यर्थम् अनेन किं ज्ञायते? शिलायामपि अग्न्यंशः अस्ति इत्येव खलु ज्ञायते। यावता तदीय सामग्री नागता तावत्पर्यन्तं सः बहिर्नायाति इत्येव। तद्वत् इन्द्रियादीनाम् अभावात् तदेव वदन्ति। पर्याप्तम् एतावदेव अत्र वक्तव्यम्। यद्वैतं न पश्यति इति उक्तम्। न हि द्रष्टुर्दृष्टेर्विपरिलोपो विद्यते अविनाशित्वात्। पश्यतु अत्र न हि द्रष्टुः दृष्टेः विपरिलोपो विद्यते अविनाशित्वात्। यदा चक्षुषा वयं रूपं पश्यामः यदा चक्षुषः पिधानं भवति वस्तु न दृश्यते परन्तु अस्य द्रष्टुः दृष्टेः विपरिलोप एव नास्ति। कुतः? सर्वदा स्वभावः। यथा अग्नेः दाहकत्वं कदापि न लुप्यते अस्यापि द्रष्टुः दृष्टिः ज्ञानं तस्य विपरिलोपो नास्ति। कुतः? अविनाशी सर्वदा वर्तते इति श्रुतिर्वदति।
परन्तु सुषुप्तौ कुतो नानुभूयते इत्युक्तौ इन्द्रियसम्बन्धो नास्ति इति कृत्वा तत्र चेत् भवतः इन्द्रियसम्बन्धः नीयते, तत्रापि विषयसम्बन्धः भवत्येव। अत एव सुखमहमस्वात्सं न किञ्चिदवेदिशम् इति वदति। इदानीम् आत्मा द्रष्टा इत्युच्यते। आत्मा द्रष्टा चेत् दर्शनक्रियायाः कर्ता इत्यर्थः। दर्शनक्रियायाः कर्ता चेत् अयं आत्मनि कर्तृत्वम् आगतम्। आत्मा कः? द्रष्टा। द्रष्टा नाम कः? दर्शनक्रियाकर्ता। क्रिया आगतैव। आत्मा पश्यति इत्युक्तौ दर्शनक्रियाश्रयः इत्येव खलु अर्थः। आत्मा भवन्तः आत्मा कर्ता नास्ति निस्सन्दः इत्यादिकं कथं वर्णयन्ति इति पृष्टे तदा अविनाशित्वा इति कथम् उच्यते इति समाधाने इति प्रश्ने समाधानमुच्यते। न हि दृष्टेर्विपरिलोपो विद्यते। आत्मदृष्टिः इति या उच्यते भवता लोके दृश्यते क्रियावाचकेन पदेन या क्रिया उच्यते, आत्मदृष्टिः इति शब्देन या दृष्टिरुच्यते तयोः एकत्वं नास्ति। आत्मदृष्टिः इति इदं वस्तु वर्तते। दर्शनं ज्ञानं वस्तु। लोके दृश्यते इति क्रिया। भवता उभयत्र एकविध एव शब्दप्रयोगः कृतः इति कृत्वा आत्मदृष्टिर्नाम क्रिया इति मन्यते। आत्मदृष्टिः इत्युक्तौ तत् स्वस्वरूपं द्रव्यं तन्न किं तद् क्रिया इति कृत्वा एतादृश्याः आशङ्कायाः अवसरो नास्ति। आशङ्का तु समीचीना। आत्मा द्रष्टा इति वदन्ति, सः साक्षी इत्यपि उच्यते। द्रष्टा चेत् दर्शनक्रियावान् इत्यर्थः। आत्मनि क्रिया अस्ति इत्यर्थः। इत्युक्तौ इयम् आत्मदृष्टिः अस्ति खलु। आत्मदृष्टिः न क्रिया। आत्मदृष्टिः तस्य चैतन्य। आत्मदृष्टिः नाम चैतन्यमेव, स्वरूपमेव स्वरूपमेव इति कृत्वा तत् क्रियात्वेन न परिगणनीयम्। कथं? लोके यद्यपि सूर्यः प्रकाशते इति प्रयोगो वर्तते। सूर्यः प्रकाशते वा? सूर्य एव खलु प्रकाशः। सूर्यप्रकाशः। सूर्य एव प्रकाशः। परन्तु सूर्यः प्रकाशते इति कथं? व्यवहरन्ति तावदेव। तत्र सूर्यापेक्षया प्रकाशः विलक्षणो नास्ति। विलक्षणो नास्ति चेदपि सूर्यस्य प्रकाशः इत्यपि व्यवहरन्ति। सूर्य एव प्रकाशः चेदपि अत्र सूर्यस्य प्रकाशः अधिको वर्तते। सूर्यः इति शब्देन गोलकं स्वीकृत्य गोलकात् प्रकाशं भिन्नं कृत्वा एते व्यवहरन्ति। परन्तु प्रकाशस्य सूर्यस्य च कोऽपि भेदो नास्ति। राहुः शिरः इति वदेव अत्रापि एवमेव व्यवस्थापनीयम् इति समाधानं वदति। न हि दृष्टेर्विपरिलोपो विद्यते। आत्मदृष्टेः कदापि लोपो नास्ति। अत्र स्थापयामः। श्वः रात्रौ अस्य अन्तिमभागं वा पठामः। शान्ति शान्ति शान्तिः। हरिः ओम् तत्सत्। श्रीरामकृष्णार्पणमस्तु। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः।
रामकृष्णाय ते नमः।